सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन विद्यालयः। मया ये श्लोकाः पाठिताः ते सर्वैः कण्ठस्थीकृताः ननु इति अपृच्छत् अध्यापकः। आम् इति उक्तवन्तः सर्वे छात्राः। एवं तर्हि एकैकशः अग्रे आगत्य मया सूचितः श्लोकः श्राव्यताम् इति आदिष्टवान् अध्यापकः। आदौ एकः छात्रः भीत्या एव अग्रे आगत्य श्लोककथनम् आरब्धवान्। अर्धं यावत् श्रावितं तावता शिक्षकः असूचयत् अलम् स्थगय इति। सः छात्रः म्लानमुखः सन् ततः प्रतिगत्य स्वस्थानं प्राप्य उपविष्टवान्। द्वितीयः छात्रः यदा आगतः तदा अपि एवमेव प्रवृत्तम्। द्वितीयः अपि स्वस्थानं गत्वा म्लानमुखतया उपविष्टवान्। अग्रे 10 छात्राः आगत्य श्लोकश्रावणे उद्यताः। ते सर्वे अपि अध्यापकस्य स्थगय इति आदेशं श्रुत्वा श्लोककथनं स्थगयित्वा स्वस्थानं गतवन्तः। धीरजः नाम बालः अपि श्लोककथनाय आगतः। सः यावत् अधर्मम् अश्रावयत् तावता अध्यापकः तमपि असूचयत् स्थगय इति। तथापि सः छात्रः तु समग्रं श्लोकं श्रावयित्वा एव स्वस्थानं प्रति अगच्छत्। साधु साधु परिश्रमम् एवमेव अनुवर्तय इति तं प्रशंसापूर्वकम् अवदत् अध्यापकः। तावता अपरः छात्रः उत्थाय श्रीमन् मया अपि एवमेव श्लोकः श्रावयितुं शक्यः, किन्तु भवता अवसरः एव न दत्तः। स्थगय इति आदेशेन भवान् मां प्रतिप्रेषितवान् इति अवदत्। तदा अध्यापकेन उक्तं श्लोकं समग्रतया श्रावयितुम् अन्ये अपि समर्थाः स्युः एव प्रायः। स्थगय इति मया उक्ते भवन्तः सर्वे कथनं स्थगयित्वा स्वस्थानं गतवन्तः। एतस्य तात्पर्यं यत् भवत्सु आत्मविश्वासः न्यूनः इति। यस्य आत्मविश्वासः सुदृढः स्यात् सः तु धैर्येण व्यवहरति। धीरजेन तदेव कृतं। श्लोकान् जानत्सु अपि अन्येषु भवत्सु आत्मविश्वासः न्यूनः। आत्मविश्वासपरीक्षणाय एव मया भवन्तः श्लोककथनाय प्रेरिताः। तत्र धीरजः एकः एव उत्तीर्णः इति।